श्रीगुरुभ्यो नमः। हरि ओं। प्रणम्य रमणं लक्ष्म्याः पूर्णबोधान् गुरूनपि व्याख्यां तत्त्वविवेकस्य करिष्यामो यथामति। इदानीम् अन्धपङ्गुन्यायेन तत्र कर्तुं शक्नुमः वा इति चेत् तत्र उत्तरं दत्तं। तत्रापि मेलनकारकः कश्चन स्वतन्त्रपुरुषः भवेदेव, अतः तथा कर्तुं न शक्यते इति उक्तम्। इदानीं तत्र केचन किं वदन्ति, तत्र केवलं द्विविधम् इति अङ्गीकुर्मः। प्रमेयः अपि अस्ति, तत्र प्रमेय वैविध्यमपि अस्ति, परन्तु द्वैविध्यमेव किमर्थम्? अथवा इत्थमेव स्वतन्त्रम् अस्वतन्त्रम् इत्येव द्वैविध्यं किमर्थम्? चतुर्विधमपि कर्तुं शक्नुमः खलु, पञ्चविधमपि कर्तुं शक्नुमः खलु इति तत्र प्रश्नः भवति। तदेव तस्य अत्र अनुवादः क्रियते। अपरे तु भावाभावतया चेतनाचेतनत्वेन वा नित्यानित्यतया वा नामरूपभेदेन वा द्वे तत्त्वे ब्रुवते। केचन किं कुर्वन्ति, भावाभावतया भावतत्त्वः अभावतत्त्वः इति तत्र किं कुर्वन्ति, द्वैविध्यं प्रदर्शयन्ति। तथा भावपदार्थाः यथा इदानीं नैयायिकाः सन्ति, ते किं कुर्वन्ति, द्रव्यगुणकर्मसामान्यविशेषसमवायाः सप्तपदार्थाः, द्रव्यगुणकर्मसामान्यविशेषसमवाय अभावाः सप्तपदार्थाः इति कुर्वन्ति। तत्र द्रव्यगुणकर्मसामान्यविशेषसमवाय इति एते षट्पदार्थाः भावपदार्थाः, तदनन्तरं सप्तमः अभावपदार्थः इति भावाभावतया तत्र विभागं कुर्वन्ति। तथैव केचन चेतनाचेतनत्वेन विभागं कुर्वन्ति। चेतनमिति एकं तत्त्वम्, अचेतनमिति एकं तत्त्वम्, अतः चेतनाचेतनरूपेण विभागः अस्ति इति केचन विभागं कुर्वन्ति। केचन नित्यानित्यतया विभागं कुर्वन्ति। द्वैविध्यमस्ति, नित्यपदार्थाः इति एकः विभागः, अनित्यपदार्थः इति अपरः विभागः इति नित्यानित्यतया विभागं कुर्वन्ति। तथैव नामरूपभेदेन वा द्वे तत्त्वे ब्रूयते। केचन नामात्मकानि तत्त्वानि तथैव रूपात्मकानि तत्त्वानि इति द्विविधानि सन्ति इति केचन तत्र व्याख्यानं कुर्वन्ति। तत्र नामरूपभेदेन इत्यत्र कः अभिप्रायः इति चेत्, शब्दार्थात्मकाः इति। नामरूपभेदेन नाम तत्र मन्दारमञ्जर्याम् अस्ति, शब्दार्थभेदेन नाम शब्दात्मकानि तत्त्वानि कानिचन, अर्थात्मकानि तत्त्वानि कानिचन इति विभागं कुर्वन्ति केचन। तच्च वैविध्यम् इत्थं केचन सम्पादयन्ति। केचन त्रैविध्यं सम्पादयन्ति। यथा अन्ये तु नामरूपकर्मभेदेन त्रयम्। केचन किं कुर्वन्ति, तत्र नामरूपकर्म इति, अत्र कर्मशब्दः सम्बन्धपरः इति श्रीनिवासतीर्थव्याख्याने 272 कर्मशब्दः सम्बन्धपरः, नामरूपकर्म इत्यत्र कर्मशब्दः सम्बन्धपरः। तच्च किमभवत्, शब्दार्थ तदुभय सम्बन्धभेदेन शब्दात्मकानि कानिचन तत्त्वानि, अर्थात्मकानि कानिचन तत्त्वानि, शब्दार्थयोर्मध्ये सम्बन्धात्मकानि कानिचन तत्त्वानि इति तत्त्वत्रयं केचन अङ्गीकुर्वन्ति। केचित् किं कुर्वन्ति, चत्वारि तत्त्वानि अङ्गीकुर्वन्ति। नाम कौमारिलाः, कुमारिलभट्टस्य अनुयायिनः मीमांसकाः चत्वारि तत्त्वानि अङ्गीकुर्वन्ति। तदेव तत्र उक्तं। केचित् द्रव्यगुणकर्मसामान्यात्मना चत्वारि, द्रव्यगुणसामान्यं कर्म सामान्यमिति
भेदेन चत्वारि तत्त्वानि तत्र अङ्गीकुर्वन्ति। तदेव तार्किकरक्षायाम् उक्तम् इति श्रीनिवासतीर्थः वदन्ति। तार्किकरक्षा इति वरदराज इति कश्चन विद्वान् अस्ति। वरदराजकृत कृतः अयं ग्रन्थः तार्किकरक्षा इति। तत्र उक्तं विशेषसमवायौ द्वौ नाङ्गीचक्रुः कुमारिलाः। कुमारिलभट्टानुयायिनः विशेषः समवायः इति पदार्थं नाङ्गीकुर्वन्ति। तच्च किमवशिष्टः? द्रव्य गुण कर्म सामान्य इति चत्वारि तत्त्वानि अवशिष्टानि। तथा च ते चत्वारि तत्त्वानि अङ्गीकुर्वन्ति। मीमांसकाः तु अभावं नाङ्गीकुर्वन्ति एव। मीमांसकाः केपि मीमांसकाः अभावं नाङ्गीकुर्वन्ति प्रत्येकतया। अभावपदार्थः अधिकरणस्वरूपम् इति ते वदन्ति। अतः तत्र अवशिष्ट षट् तत्रापि द्वौ ते नाङ्गीकुर्वन्ति। विशेषसमवायौ द्वौ ते नाङ्गीचक्रुः। अतः चत्वारि तत्त्वानि कौमारिलभट्टानुयायिभिः अङ्गीकृतानि। तदनन्तरम् एके समवायेन सहोक्तानि पञ्च। एके नाम तत्रैव मीमांसायामेव प्राभाकराः इति सन्ति। तत्र कुमारिलपक्षः एकः पक्षः, प्रभाकरभट्टस्य अपरः पक्षः। प्रभाकरभट्टस्य पक्षः गुरुपक्षः इति वदन्ति। तथा च एके नाम गुरवः प्राभाकराः। ते किं कथयन्ति? समवायः अस्ति, तथा च पञ्चतत्त्वानि ते अङ्गीकुर्वन्ति। द्रव्य गुण कर्म सामान्य समवायः इति पञ्चतत्त्वानि ते अङ्गीकुर्वन्ति। तदेव तत्र उक्तं, यथोक्तं तत्रैव तार्किकरक्षायां पञ्चार्थान् गुरवः प्राहुः विशेषाभाववर्जितान् इति तार्किकरक्षायाम् उक्तम्। न च पञ्चार्थान् गुरवः प्राहुः, गुरवः नाम प्राभाकराः। ते पञ्चार्थान् किं न अङ्गीकुर्वन्ति? विशेषाभाववर्जितान्, विशेषं तथा च अभावं न अङ्गीकुर्वन्ति। तथैव अपरे नाम के इदानीं बौद्धाः। ये किं कुर्वन्ति? पञ्चतत्त्वानि अङ्गीकुर्वन्ति, परन्तु प्रत्येकतया भिन्नमेव। रूप विज्ञान वेदना संज्ञा संस्कार इति पञ्चतत्त्वानि ते अङ्गीकुर्वन्ति। तत्र रूपस्कन्धः नाम किं? तत्र पञ्चस्कन्धाः तैः अङ्गीकृताः। स्कन्धाः इति ते वदन्ति। पञ्चस्कन्धाः नाम वयं तत्त्वम् इति वदामः, तथा ते स्कन्ध इति वदन्ति। तत्र पञ्चस्कन्धाः ते अङ्गीकुर्वन्ति, पञ्चस्कन्धान् ते अङ्गीकुर्वन्ति। तत्र प्रथमस्कन्धः किमस्ति? रूपस्कन्धः। रूपस्कन्धे किं किं भवति? रूप 273 तत्र श्रीनिवासतीर्थटीकायां। रूपेत्यतः पूर्वं बौद्धाः इति शेषः। अत्र मूले अपरे रूपविज्ञान इत्यस्ति। रूप इति पदात् पूर्वं बौद्धाः इति तत्र शेषपूरणं कर्तव्यं। तथा च वाक्यं किं भवति? अपरे बौद्धाः रूपविज्ञान वेदना संज्ञा संस्कारात् पञ्च इत्यादि। तत्र पञ्चस्कन्धान् ते अङ्गीकुर्वन्ति। प्रथमस्कन्धः अस्ति रूपस्कन्धः। तत्र किमस्ति? रूप रस गन्ध स्पर्श शब्दात्मकः परमाणवः, पञ्चपरमाणवः रूपस्कन्धाः इति कथ्यन्ते। तच्च एकम् अभवत्। अपरं किमस्ति? विज्ञानस्कन्धः। विज्ञानस्कन्धः नाम किं? निर्विकल्पकं ज्ञानं। तत् सविकल्पकं ज्ञानं निर्विकल्पकं ज्ञानम् इति ज्ञानं द्विविधमस्ति। तत्र निर्विकल्पकं ज्ञानं किमस्ति? विज्ञानस्कन्धः भवति। इदानीं प्रकारविशेषरूपेण यद् ज्ञानं भवति तत् सविकल्पकं ज्ञानं। प्रकारविशेषरूपेण यत् ज्ञानं न भवति तत् निर्विकल्पकं ज्ञानं। तत् निर्विकल्पकं ज्ञानं विज्ञानस्कन्धः इति ते वदन्ति। वेदनास्कन्धः नाम सुखदुःखे, सुखं दुःखम् इति यत् द्वयमस्ति तस्य वेदनास्कन्धः इति नाम। संन्यासस्कन्धः नाम सविकल्पकं ज्ञानं। सविकल्पकं ज्ञानं संन्यासस्कन्धः भवति। संस्कारस्कन्धः नाम समनन्तरप्रत्ययः। तत्र एकज्ञानानन्तरम् अनन्तरं पुनः ज्ञानं भवति। ते तु क्षणिकवादिनः खलु। ज्ञानम् एकं क्षणमेव तिष्ठति, तदनन्तरम् अन्यस्मिन् क्षणे अपि
अन्यज्ञानम् उत्पद्यते तत् समनन्तरप्रत्ययः तदनन्तरं यद् उत्पद्यते तत्र तत् संस्कारस्कन्धः इति ते वदन्ति इति पञ्च इति के वदन्ति बौद्धानाम् उक्त्वा इदम् एतादृशरीत्या बहवः विभागं कुर्वन्ति परन्तु तत् सर्वम् अनुपपन्नम् इदं सर्वमपि असमीचीनमेव किमर्थम् इति चेत् अत्र केषाञ्चित् स्वरूपेणेव भावात् अत्र केषाञ्चन कानिचन तत्त्वानि अङ्गीकुर्वन्ति खलु तत्र केषाञ्चन तत्त्वानां स्वरूपमेव नास्ति यथा इदानीं अनुगत सामान्यमिति तत्त्वमेव नास्ति इति वयं साधयामः विशेष इति तत्त्वमपि नास्ति इति साधयामः समवायः इति तत्त्वमेव नास्ति तस्य स्वरूपमेव नास्ति इति वयं साधयामः तानि तत्त्वानि ये अङ्गीकुर्वन्ति तेषां मतं तेनैव निरस्तं भवति अन्यस्य च तत्र का समस्या इति चेत् परमप्रमेयस्य इदानीं परमप्रमेयस्य च अवान्तरत्वप्राप्त्या परिगणनस्य वैयर्थ्यप्रसङ्गः इदानीम् अस्माकं मोक्षार्थं कः प्रधानः अस्ति परमेश्वरः प्रधानः अस्ति स च परमप्रमेयः कः भवेत् तदेव तत्र उक्तं मुमुक्षुणा स्वतन्त्रतया ज्ञेयसे ईश्वरतत्त्वस्य इदानीं मोक्षार्थं खलु सर्वेपि प्रयत्नं कुर्वन्ति तत्र च मुमुक्षुः कं समीचीनतया नाम ज्ञातुमिच्छति परमेश्वरं समीचीनतया ज्ञातुम् इच्छति स च परमज्ञेयः सः एव स च परमप्रमेयः स एव भवेत् परन्तु तादृशं परमप्रमेयं भवन्तः किं कुर्वन्ति अवान्तरे स्थापयित्वा परिगणनं कुर्वन्ति इदानीं भावाभाव इति विभागं कुर्मः चेत् तत्र भावपदार्थेषु तस्य किं भवति विभागः भवति चेतनाचेतनम् इति कुर्मः चेदनपि चेतनेषु अपि सः अपि अन्यतमः तथा भवति नित्यानित्यम् इति कुर्मः चेत् नित्येषु सः अपि अन्यतमः नामरूपभेदेन कुर्मः चेदपि सः सः अपि अन्यतमः इति विभागे एव सः अपि अन्तर्भवति परन्तु प्रधानत्वं तस्य न सिद्ध्यति अतः तादृशरीत्या तादृशस्य परमप्रमेयस्य विष्णु परमप्रमेयस्य अथवा परमेश्वरस्य परिगणना एव व्यर्था भवति किमर्थं परमतया यस्य ज्ञानम् आवश्यकं तस्य अवान्तरविभागे भवन्तः स्थापयन्ति चेत् तादृश परिगणनं तस्य विषये व्यर्थमेव भवति इति दृष्ट्या एतत् सर्वमपि यः अयं विभागः कृतः अन्यैः सः विभागः असमीचीनः अस्माकं विभागं तु स्वतन्त्रम् अस्वतन्त्रम् इत्यस्ति तत्र स्वतन्त्रः साक्षात् विष्णुः प्रधानः एव अस्ति अतः एक एव तत्त्वं स्वतन्त्रतत्त्वम् अस्ति सः परमेश्वरः विष्णुः एव अस्ति अस्माकं तथा च अवान्तरत्वप्राप्तिः अस्माकं सिद्धान्ते नास्ति परमप्रमेयस्य अवान्तरत्वप्राप्तिः अस्माकं सिद्धान्ते नास्ति अतः अस्माकं सिद्धान्ते वैयर्थ्यं नास्ति इति ते वदन्ति अद्य दिनस्य पाठः श्वः अग्रिमं भागं पाठः ಆಚಾರ್ಯ ಈ ತತ್ವ ಅಥವಾ ತತ್ವ ವಿಭಾಗದ ವಿಷಯದಲ್ಲಿ ಅವು ಈ ಶಾಸ್ತ್ರದಲ್ಲಿ ಪ್ರಮಾಣವನ್ನು ಆಧರಿಸಿ ಅವರು ಆಕ್ಚುಲಿ ಉದಾಹರಣೆ ಕೆಲವೊಂದು ವಸ್ತುನೇ ಇಲ್ಲ ಈ ಬೇರೆಯವ್ರು ಮಾಡುವಂತದ್ದು ಅದ್ರ ಪ್ರಮಾಣ ಸುಮ್ಮನೆ ಮನ್ಸಿಗೆ ಬಂದಂಗೆ ಹಾಕೊಳ್ಳೋದು ಹೇಗದು ಆಕ್ಚುಲಿ ಅದು ಪ್ರಮಾಣ ಇಲ್ದಿರೋದು ಒಂದು ವಸ್ತು ವಿಭಜನೆ ते अनुभवम् आधारीकृत्य इत्थं विभागं कुर्वन्ति नाम तेषाम् अनुभवानुसारेण तेषां युक्त्या ते तथा अङ्गीकुर्वन्ति परन्तु आचार्यः तदपि इतोपि सूक्ष्माः युक्तिः प्रदर्श्य इतोपि सूक्ष्माः युक्तिः प्रदर्श्य तेषाम् आवश्यकता नास्ति इति खण्डयन्ति यथा इदानीं समवायः नापेक्षितः समवायः अपेक्षितः किमर्थमिति ते वदन्ति खलु समवायः किमर्थम् अपेक्षितः इति ते वदन्ति तेषां मतानुसारेण काश्चन युक्तयः भवन्ति समवायस्य अङ्गीकारे परन्तु
ताः युक्तयः अपि खण्डयित्वा आचार्यः समवायस्य अपेक्षा नास्ति संयोग एव अलम् इति वदन्ति इत्थम् ಅಂದ್ರೆ ಪ್ಯೂರ್ ಅದೇ ಲಾಜಿಕ್ ಬೇಸ್ಡ್ ಆಕ್ಚುಲಿ ಒಂದು ವಸ್ತುವನ್ನ ಡಿರೈವ್ ಮಾಡೋದಾ ಹೇಗದು ಪ್ಯೂರ್ ಲಾಜಿಕ್ ಬೇಸ್ಡ್ ಅವರು ಅವರು ಪ್ರಮಾಣ ಅಂದ್ರೆ ಶಾಸ್ತ್ರದಲ್ಲಿ ಪ್ರಮಾಣ ಪ್ರಮಾಣ ಇರೋದಿಲ್ಲ शास्त्रे न भवति खलु शास्त्रे तु स्पष्टतया अयं विभागः न दर्शितः सर्वमपि अनुवादः एव इत्थम् इत्यवदन्ति इत्थम् इत्थं वदन्ति इति अस्ति नाम यत् वेदेष्वपि वेदेषु वेदमेव ते प्रमाणत्वेन अङ्गीकुर्वन्ति तत्र तु स्पष्टतया नास्ति खलु अतः अनुभवाधारेणेव ते विभागं कुर्वन्ति ಅಲ್ಲ ವಿಭಾಗ ವಿಭಾಗ ನಾನು ಹೇಳ್ತದ್ದು ವಸ್ತು ಫಾರ್ ಎಕ್ಸಾಂಪಲ್ ಅದು ಯಾವ್ದು ಸಾಮಾನ್ಯ ಯಾವ್ದೊಂದು ಹೇಳಿದ್ರಲ್ಲ ಆ ವಸ್ತುನೇ ಇಲ್ಲ ಆಕ್ಚುಲಿ तदेव तदेव विभाग नाम स एव पदार्थविभागः इत्यर्थः पदार्थविभागः नाम किं तदनन्तरं विभागः कुर्वन्ति उद्देशं कुर्वन्ति इदानीम् अनुगतप्रतीतिं साधयितुं ते सामान्यं तत्त्वम् अङ्गीकुर्वन्ति आचार्याः वदन्ति प्रतीतिरेव नास्ति अनुगतिप्रतीतिः निर्वाहार्थं सामान्यस्य अपेक्षा नास्ति भिन्नश्च भिन्नधर्माश्च इति शास्त्रे उक्तमस्ति अतः अनुगतप्रतीतिः सम्पादयितुं तत्र सामान्यस्य आवश्यकता नास्ति तथा च एकप्रतीतिः कथं सादृश्येनैव तस्य निर्वाहः कर्तुं शक्नुमः इति आचार्यः वदति तथा इतोपि सूक्ष्माः युक्ताः प्रदर्शय तेषां मतं खण्डयति तस्य प्रमाणं तस्य शास्त्रे सम्मतिमपि अस्ति इति तत् विवेकादिग्रन्थानां कोटेशन् अपि दास्यति आचार्य समवायादि निराकारः कुत्र कुत्र कृतः आचार्य अन्व्याख्याने अस्ति तत्त्वनिर्णये अस्ति तत्त्वनिर्णये तु कृतः अन्व्याख्याने अपि कृतः अन्व्याख्याने विस्तारेण कृतः वैशेषिकादिकम् अस्तु अस्तु इदं तु सर्वं भवतां किम् इन्पुट् कथं विस्तारेण एतत् सर्वं भवति इति वयम् अग्रे ज्ञातुम् इच्छामः तदर्थं फस्ट् काण्टेण्ट् इति वदामः खलु पुस्तकस्य आदौ तदिदानीं क्रियते अस्तु तर्हि अद्य पाठस्य समाप्तिं कुर्मः। नमस्कार आचार्य नमस्ते।